देवादरं शुद्रोहं महादेवाशनं दः श्रीगन्धकाधरं देवं नारीधरं सदारदोषं शिवं शिवं शुभं दैग्रपविग्रहां द्रविण नारीधरं सदारद अमृतमहानैवेद्यं नैवेदयामि भुवनायुधाः प्रभरायुधाः भ्रनायुधा ब्रह्मणः यशुधाः श्रीगन्धकाधरप्रीदं तद्वादेवदान्मै पंचमुखदीपं कर्पूरनीराञ्जनदीपं दर्शयामि ॐ सदं देव सदं जीवदेवः सुदेवः राजाधिराजाय प्रसन्नघासिनी नमो ग्रियं भवैः स्मरणाय दुर्महे समे कामां कामकामाय विद्यं कामेश्वरो वैः शरदोदयादो कुबेराय वैश्वरणाय महाराजाय नमः आदित्याय सोमाय मंगलाय बुधाय जय गुरु शुक्र शनिवक्ष राघवे खेदवे नमो नमः शनीश्वर देवात्मदेवदानं पंचमुखदीप कर्पूरनीराञ्जनदीपं दर्शयामि ओं योवां पुष्पं वेदां पुष्पवां भुजवाहन् भवति